नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। यमत्र रश्मि आदौ प्रमुखवार्ताः। रामजन्मभूमि विषये विवादपरामर्शं करोति मुस्लिं लीग संस्थान अध्यक्षः। शीर्षन्यायालयविधि प्रस्तावहेतुना अङ्गीकरोत्। बाबरी वഖഫ് भूम्याम् अस्ति इति पाणक्काड सादिक अली ശിഹാബ് തങ്ങൾ। वङ्गराष्ट्रे हैन्दवानाम् उपरि प्रचलन् सर्वकारीय आतङ्कतां विरुध्य देहल्यां प्रतिषेधं दृढमभवत्। विविधदेशीयसङ्घटनाः संयुक्ततया बङ्ग्लादेश हाईकमिशन् कार्यालयं प्रति समागमम् अकुर्वन्। इण्डी सख्ये नेतृपरिवर्तनमुन्नाय संघर्षः प्रचलति। ममता बानर्जी इण्डी सख्य नेतृत्वं स्वीकुर्यादिति लालू प्रसाद यादव च उन्नायत। कांग्रेस दलस्य विमुखता गंभीरा नास्ति इति आर्जेडी अध्यक्षः। वार्ताः विस्तरेण। सिरियायाः सामान्यजनानां द्रोहं कृत बशार अल असद प्रशासनकाराणाम् उद्योगस्थानां नामानि प्रकाशयति इति एचटीएस मेधावी हयात तहरीर अल शम नेता अबू मुहम्मद अल जोलानी समूहमाध्यमे विषयममुं स्पष्टयत। सिरियायां रासायुधकेन्द्रेषु इस्राയേൽ व्योमाक्रमणम् अनुवर्तते। सिरिया प्रजाः प्रति अत्याचाराणि कृतान् बाशर अल असद सर्वकारस्य उद्योगस्थानां पट्टिकां प्रकाशयतीति विमत उद्घूर्णता संघटना नेता अबू मुहम्मद अल जोलानी विषममुं प्रस्तावयत्। डमास्कस् अधिनिवेशात् परम् अस्य यथार्थनामे अहमद अल शारा इत्यस्मिन् वार्ता टेलिग्राम अभिलेखायां सूचना प्रदत्ता। उद्योगस्थानां विषये सूचना प्रधानाय पारितोषिकं प्रदास्यतीति संघटना नेता अवदत्। साहचर्येऽस्मिन् डमास्कसे इस्राയേൽ व्योमाक्रमणम् अकरोत्। रासायुधनिर्माण फैक्टरी लक्ष्यीकृत आसीत् आक्रमणम्। उद्घूर्णितावादीनां पक्षे रासायुधप्राप्तिनिवारणाय आसीत् आक्रमणं कृतमिति इस्राയേൽ विशदयत्। गतदिनद्वयेन इस्राയേൽ सिरियायां सैनिकप्रक्रमाः आचरति। रासायुधशेखरस्य सुरक्षाविधानाय सिरियायै UN निर्देशम् आदत्। UN रासायुधनिरोधनसङ्घटना पूर्व सूचनां प्रदात्। वार्तादलं जनम्। गासायाम् इस्राയേൽ सेनां प्रति प्रवृत्ते आक्रमणे 3 सैनिकाः निहताः सन्ति। सैनिकशिबिरात् इस्राയേलं प्रति निवृत्तिकाले आसीत् आक्रमणं जातम्। 12 सैनिकेभ्यः गुरुतरपरिक्षतिः अभवत्। सैनिकानां कवचितयानं प्रति हमास् आतङ्कवादिनः क्षेपणी आक्रमणम् अकुर्वन्। दक्षिण लेबनन् स्वान्तेषु हिज्बुल्ला केन्द्रेभ्यः अधीनितानि आयुधानि इस्राയേൽ सेना नाशयत्। हिज्बुल्लां निरायुधीकरणाय लेबनन् सैन्येन प्रवृत्तधारणायाः साफल्यं भवति आयुधानां नाशनम्। महाकुम्भमेलायै भागग्रहणाय समागच्छन् तीर्थाटकेभ्यः सुविधा प्रकल्पनाय 3,000 विशेष रेल सेवनानि प्रकल्पितानि सन्ति। रेलवे मन्त्री अश्विनी वैष्णव विषयममुं प्रकाशयत्। कुम्भमेला सुविधानां प्रकल्पनायै 5,000 कोट्यधिकरूप्यकाणि रेल संस्था व्ययीकृतानि सन्ति। गङ्गानद्यां विनिर्मितसेतुम् अयं संशोधयत्। महाकुम्भमेलायां भागं ग्रहणाय समाजयन् भक्तेभ्यः यात्रायां सुविधा प्रकल्पनाय 3,000 रैल्यानानि विषये सेवनानि करिष्यन्ति। विषयसेवनानि सहितं 13,000 रैल् सेवनानि प्रकल्पितानि सन्ति इति रेल्वे मन्त्री अश्विनी वैष्णव विज्ञापयत्। कुम्भमेला सुविधा प्रकल्पनाय 5,000 कोट्यधिकरूप्यकाणि रेल संस्था व्ययीकरोत्। सुविधा प्रकल्पनाय अवलोकनाय वाराणस्याः प्रयागराज पर्यन्तं मन्त्री रेल यात्राम् अकरोत्। गङ्गानदी उपरि निर्मित न्यूनता सेतोः परिशोधना पूर्तीकृता। अविलम्बं प्रधानमन्त्री सेतु उद्घाटनं करिष्यति इति अश्विनी वैष्णव विज्ञापयत्। मोबैल् अनरिसर्व् टिकेट् सिस्टम् प्रयागराजे अद्योपयोगं करिष्यति। पुरी रथयात्रायां सुविधेयम् उपयुक्तं जादिति मन्त्री अवोचत्। महाकुम्भमेला अनुबन्ध्य प्रयागराज वाराणसी मार्गे लोकपातावर्धनं सम्पन्ना। झांसी प्रयागराज सुबोधरगंज नैनी चियोकी पत्तनेषु द्वितीयप्रवेशनं द्वारा विनिर्मितम्। रैल् पत्तनेषु नियन्त्रणकोष्ठाः सज्जीकृताः सन्ति। प्रयागराज पत्तनस्य प्रधान नियन्त्रणकोष्ठाः तत्समय अवलोकनं सूचनाः प्राप्स्यन्ति। महाकुम्भनगरात् CCTV कैमरा दृश्यानि च अत्र लभ्यन्ते। प्रयागराजस्य विभिन्न रैल् पत्तनेषु 46 निस्थानकानि 23 विश्रान्तिकेन्द्राणि च विनिर्मितानि सन्ति।
एकविंशति संवाराः पिण्डलः च विनिर्मिताः 450-500 टिकेटिंग सुविधा प्रकल्पिताः सन्ति। जनवरी 13 दिनाङ्कः पौषपूर्णदिने प्रारस्यमान महाकुम्भमेला फेब्रुवरी 16 दिनाङ्कः महाशिवरात्रिदिने समापेष्यति। वार्तादलं जनम्। रामजन्मभूमि विषये विवाद परामर्शं करोति केरला मुस्लिं लीग राज्याध्यक्षः। बाबरी वक्फ भूम्याम् अस्ति इति पाणकाड सादिक अली शिहाब तंगळ शीर्षन्यायालय विधिप्रस्ताव हेतुना अङ्गीकरोत्। मुस्लिं पर्सनल लॉ बोर्ड अङ्गीकारं च अनेन हेतुना अभवत् इति सादिक अली तंगळ प्रास्तौत। वङ्गराष्ट्रे हैन्दवानाम् उपरि प्रचलन् सर्वकारीय आतङ्कतां विरुध्य देहल्यां प्रतिषेधं दृढं जातम्। विविधदेशीयसङ्घटनाः संयुक्ततया बाङ्ग्लादेश हाईकमिशन् कार्यालयं प्रति समागमम् अकुर्वन्। स्त्रीणां न्यूनपक्षाणाम् उपरि प्रचलन् अत्याचारः भारतं नानुमीयते इति जनसमागमम् अभिसम्बोधनं कृत्वा संसदीयाङ्गा साध्वी ऋदम्बरा प्रास्तौत। विषये UN अधीनतां च महाशया सम्प्रार्थयत्। वङ्गराष्ट्रे प्रचलन् हिन्दुवंशहत्यां विमर्शयति नोबेल् पुरस्कारजेता मानवाधिकार प्रवर्तकः कैलाश सत्यार्थी। वङ्गराष्ट्रस्य स्थितिः भीतिदा वर्तते। न्यूनपक्षान् प्रति आक्रमणानि वङ्गदेशीयेषु सामान्यजनेषु भीतिं जनयति। विषये श्रद्धां कर्तुं तत्कालीन प्रशासनकारं मुहम्मद यूनुस् सर्वकारं सम्प्रार्थयति इति कैलाश सत्यार्थी प्रास्तौत। 2020 शान्तिपालनाय नोबेल् सम्मानम् अवाप्तौ कैलाश सत्यार्थी मुहम्मद यूनुस् च। इंडी सख्ये नेतृपरिवर्तनमुन्नाय संघर्षः प्रचलति। ममता बानर्जी इंडी सख्य नेतृत्वं स्वीकुर्यादिति लल्लू प्रसाद यादव च उन्नायत्। कांग्रेस दलस्य विमुखता गंभीरा नास्ति इति RJD अध्यक्षः प्रास्तौत। हरियाणा महाराष्ट्रादिराज्येषु इंडी सख्येन अभिमुखीकृताय पराजताय हेतुः कांग्रेस दलस्य कांग्रेस मुख्यदलानां चिन्तनं। नेतृपरिवर्तनम् उन्नीय सख्यदलानि आविश्यम् उन्नयति सति RJD अध्यक्षः लल्लू प्रसाद यादव च नेतृस्थाने परिवर्तनाय आविश्यम् उन्नयत्। ममता बानर्जीं नेतृत्वस्थाने अवरोधयति चेत् दोषे नास्ति। कांग्रेस दलस्य विमुखतां गंभीरं नास्ति इति च लल्लू प्रसाद यादव व्यक्तयत्। मुख्यमंत्री नीतीश कुमार यात्रा पे जा रहे लालू की। न तो ममता जी को दे दिया जाए। 25 में बोल रहे सरकार फिर से बना रहे हैं लालू जी। हाँ बनाएंगे। सर नीतीश कुमार दावा कर रहे हैं कि 225 सीट जीतेंगे NDA। अरे पहले आप NCV शरद पवार विभागं शिवसेना उद्धव विभागं समाजवादी दलं च ममतायाः नेतृत्वम् अनुकूलयन्ति। संसत् प्रतिपक्षदलायैः उन्नीतेषु विषयेषु च अनेकं प्रकटं वर्तते। संसत्सभायैः बहिः प्रतिपक्षं प्रतिषेधयति चेदपि कांग्रेस सख्यदलानां संसदीयाङ्गाः विमुखः सन्ति। संसत्सभा प्रक्रमः निरन्तरं विघ्नयति। कांग्रेस इत्यतः वामपक्षाः दलाः च विरोधं प्रकटयन्। भाजपादलं नरेन्द्रमोदी च प्रतिरोधाय कांग्रेस वार्ता संस्कृतमत्र सम्बध्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् TV.com सन्दृश्यतां। शुभं भूयात्।